नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः षड्विंशतितमः श्लोकः अहमत्र पठामि। न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। अथ श्लोकस्य पदच्छेदः न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। अथ श्लोकस्य अस्य अन्वयः विद्वान् कर्मसङ्गिनाम् अज्ञानां बुद्धिभेदं न जनयेत् युक्तः समाचरन् सर्वकर्माणि जोषयेत्। अनन्तरं श्लोकस्य सारांशः च भगवान् कृष्णः अर्जुनं प्रति इत्थं वदति तत्त्वज्ञः विद्वान् अज्ञानिनां कृते मूर्खान् उपदेशान् दत्त्वा तेषां मनश्चाञ्चल्यं न कारयेत्। समचित्तरूपेण प्रवर्तमानः सन् सकलकर्माणि तेभ्यः समीचीनरूपेण विदुषा करणीयम्। एषः एव श्लोकस्य सारांशः। धन्यवादः।